श्रीमद्भागवते पंचमस्कंधे अथ तृतीयोऽध्यायः श्रीशुक उवाच नाभिरपत्यकामो प्रजया मेरुदेव्या भगवन्तं यज्ञपुरुषं अवहितात्मा यजत तस्य हवावश्रद्धया विशुद्धभावेन यजतः प्रवर्गेषु प्रचरत्सु द्रव्यदेशकालमन्त्रत्विग्दक्षिणाविधानयोगोपपत्त्या दुरधिगमोऽपि भगवान् भागवतवात्सल्यतया सुप्रतीक आत्मानम् अपराजितम् निजजनाभिप्रेतार्थविदित्सया गृहीतहृदयो हृदयङ्गमम् मनोनयनानन्दनावयवाभिरामम् आविश्चकार अतः तमाविष्कृतभुजयुगलद्वयम् हिरण्मयम् पुरुषविशेषम् कपिशकौशेयाम्बरधरम् उरसिविलसच्छ्रीवत्सललामम् दरवरवनरुहवनमालाचूर्य अमृतमणिगदादिभिरुपलक्षितम् स्फुटकिरण प्रवर मुकुटकुण्डल कटककटिसूत्रहारकेयूर नूपुराद्यङ्गभूषण विभूषितम् ऋत्विक् सदस्य गृहपतयोधना इवोत्तमदनम् उपलभ्य स बहुमानम् अर्घणेनावनत शीर्षाण उपतस्तुः ऋत्विजूचुः अर्हसि मुहुरर्हत्तमार्हणम् अस्माकम् अनुपथानां नमो नम इत्येतावत् सत् उपशिक्षितं कोऽर्हति पुमान् प्रकृतिगुणव्यतिकरमतिरनीश ईश्वरस्य परस्य प्रकृतिपुरुषयोः अर्वाक्तनाभिर्नामरूपाकृतिभिरूपनिरूपणम् सकलजननिकाय व्रजिन निरसन शिवतम प्रवरगुणगणैक देशकथनाधृते परिजनानुराग विरचित शबल संशब्द सलिल सित किसलय तुलसिका दूर्वाङ्कुरैः अपि संभृतया सपर्यया किल परम परितुष्यसि अथानयापि न भवत इज्योरुभारभरया समुचितम् अर्थमिहोपलभामहे आत्मन एवानुसवनम् अञ्जसा व्यतिरेकेण भो भूयमानाशेष पुरुषार्थस्वरूपस्य किन्तु नाथाशिष आशासानानाम् एतदभिसंराधनमात्रम् भवितुमर्हति तद्यथा बालिशानाम् स्वयमात्मनः श्रेयः परमविदुषाम् परम परम पुरुष प्रकर्षकरुणया स्वमहिमानम् चापवर्गाख्यम् उपकल्पयिष्यन् स्वयम् नापचित एवेतरवदिहोपलक्षितः अथायमेव वरो ह्यर्हत्तमयर्हि बर्हिषि राजर्षेः वरदर्षभो भवान्निजपुरुषेषण विषय आसीत् असङ्गनिषितज्ञानानलविदूताशेषमलानाम् भवत्स्वभावानाम् आत्मा रामाणाम् मुनीनाम् अनवरत परिगुणितगुणगणपरममङ्गलायन गुणगणकथनोऽसि अथ कथञ्चित् स्खलन क्षुत्पतन जृम्भण दुरवस्थानादिषु विवशानां न स्मरणाय ज्वरमरणदशायाम् अपि सकलकश्मलनिरसनानि तव गुणकृतनामधेयानि वचनगोचराणि भवन्तु किञ्चायम् राजर्षिः अपत्यकामः प्रजां भवादृशीम् आशासान ईश्वरम् आशिषां स्वर्गापवर्गयोरपि भवन्तम् उपधावति प्रजायाम् अर्थप्रत्ययो धनदम् इवाधनः फलीकरणम् को वा इह ते पराजितोपराजितया मायया नवसितपदव्यानावृतमतिः विषयविशरयानावृतप्रकृतिः अनुपासितमहच्चरणः
यदुहवावतव पुनरदभ्रगर्तरिह समाहूतस्तत्रार्तधिया मन्दानां नस्तद्यद्देवहेलनं देवदेवार्हसि साम्येन सर्वान् प्रतिवोढुमविदुषां श्रीशुक उवाच इति निगदेनाभिष्टूयमानो भगवान् अनिमिषर्षभो वर्षधराभिवादिताभिवन्दितचरणः सदयमिदमाह श्रीभगवानुवाच अहो बताकं ऋषयो भवद्भिः अविदधगीर्भिः वरम् असुलभम् अभियाचितो यद् अमुष्यात्मजो मया सदृशो भूयादिति ममाकमेवाभिरूपः कैवल्यादथापि ब्रह्मवादो न मृषा भवितुमर्हति ममैव हि मुखं यद्विजदेवकुलम् तत आग्नेद्रिये अंशकलय अवतरिष्यामि आत्मतुल्यम् अनुपलभमानः श्रीशुक उवाच इति निशामयन्त्या मेरुदेव्याः पतिम् अभिधायान्तर्धदे भगवान् बर्हिषितस्मिन्नेव विष्णुदत्त भगवान् परमर्षिभिः प्रसादितो नाभेः प्रियचिकीर्षया तत् अवरोधायने मेरुदेव्यां धर्मान् दर्शयितु कामो वातरशनानां श्रमणानां ऋषीणाम् ऊर्ध्वमन्थिनां शुक्लया तनुवावततार इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्दे नाभिचरिते ऋषभावतारो नाम तृतीयोऽध्यायः।